ॐ नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्महृदयादिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। प्रायेणाल्पायुषः सभ्या कलावस्मिन् युगे जनाः मन्दाः सुमन्दमतयो मन्दभाग्या हि पादृताः। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतां तमोऽन्धं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। स वै पुंसां परो धर्मो यतो भक्तिरधोक्षजे अहैतुकी अप्रतिहता ययात्मा सुप्रसीदति। वासुदेवे भगवती भक्तियोगः प्रयोजितः जनयत्यासु वैराग्यं ज्ञानं च यदहैतुकम्। धर्मस्वनुष्ठितः पुंसां विश्वक्सेन कथासु यः नोत्पादयेद्यदि रतिं श्रमयेव हि केवलम्। वदन्ति तत्तत्त्वविदस्तत्त्वं यज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवानिति शब्द्यते। अतः पुंभिर्द्विजश्रेष्ठा वर्णाश्रमविभागशः स्वनुष्ठितस्य धर्मस्य संसिद्धिर्हरितोषणम्। यदनुध्यासिना युक्ताः कर्मग्रन्थिनिबन्धनं छिन्दन्ति कोविदास्तस्य को न कुर्यात् कथारतिम्। शुश्रूषो श्रद्दधानस्य वासुदेवकथारुचिः स्यान्महत्सेवया विप्राः पुण्यतीर्थनिषेवनात्। शृण्वतां स्वकथाः कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्थो ह्यभद्राणि विधुनोति सुहृत्सताम्। तदा रजस्तमो भावाः कामलोभादयश्च ये चेत एतैरनाविद्धं स्थितं सत्त्वे प्रसीदति। भिद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे। एते चां सकलाः पुंसः कृष्णस्तु भगवान् स्वयम् इन्द्रारिव्याकुलं लोकं मृडयन्ति युगे युगे। स वेदधातुः पदवीं परस्य दुरन्तवीर्यस्य रथाङ्गपाणेः यो मायया सन्ततयानुवृत्त्या भजेत तत्पादसरोजगन्धम्। न यद्वचश्चित्रपदं हरेर्यशो जगत्पवित्रं प्रगृणीत कर्हिचित् तद्वायसं तीर्थमुशन्ति मानसा न यत्र हंसा निरमन्त्युशिक्षयाः। तद्वाग्विसर्गो जनताघविप्लवो यस्मिन् प्रतिश्लोकमबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः। नैष्कर्म्यमप्यच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनं। कुतः पुनः शश्वतभद्रमीश्वरे न चार्पितं कर्म यदप्यकारणम्। त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेर्भजन्न पक्वोऽथ पतेत्ततो यदि। यत्र क्व वा भद्रमभूदमुष्य किं को वार्थ आप्तो भजतां स्वधर्मतः। तस्यैव हेतोः प्रयतेत कोविदो न लभ्यते यद्भ्रमतामुपर्यधः।
तल्लभ्यते दुःखवदन्यतः सुखं कालेन सर्वत्र गभीररंहसा एतद्धि आतुरचित्तानां मात्रास्पर्शेच्छया मुहुः भवसिन्धुप्लवो दृष्टो हरिचर्यानुवर्णनम् अनर्थोपशमं साक्षात् भक्तियोगमधोक्षजे लोकस्याजानतो विद्वांश्चक्रे सात्वतसंहिताम् यस्यां वै श्रूयमाणायां कृष्णे परमपूरुषे भक्तिरुत्पद्यते पुंसः शोकमोहभयापहा आत्मा रामाश्च मुनयो निर्ग्रन्था अप्युरुक्रमे कुर्वन्त्यहैतुकीं भक्तिम् इत्थं भूतगुणो हरिः नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितम् विपदः सन्तु ताः शश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनं यत् स्यात् अपुनर्भवदर्शनम् जन्मैश्वर्यश्रुतश्रीभिरेधमानमदः पुमान् नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरम् शृण्वन्ति गायन्ति गृह्णन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितं जनाः त एव पश्यन्त्यचिरेण तावकं भवप्रवाहो परमं पदाम्बुजम् अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्दी दृढं पाण्डुषु वृष्णिषु त्वयि मेऽनन्यविषया मतेर्मधुपते सकृत् रतिम् उद्वहता दग्धा गङ्गेवौघम् उदन्वती सर्वं कालकृतं मन्ये भवतां च यदप्रियं सपालो यद्वशे लोको वायोरिव घनावलिः न ह्यस्य कर्हिचित् राजन् पुमान् वेदविधित्सितं यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोऽपि भवायनस्त्वं भव विश्वभावना त्वमेव माताथ सुहृत्पतिः पिता त्वं सद्गुरुर्नः परमं च दैवतं यस्यानुवृत्त्या कृतिनो बभूविमा नित्यं निरीक्षमाणानां यदपि द्वारकौकसां न वितृप्यन्ति हि दृशः श्रियो धामाङ्गमच्युतम् उद्दामभावपिशुनामलवल्गुहास व्रीडावलोकनिहतो मदनोऽपि यासां सम्मुह्य चापमजहात् प्रमदोत्तमास्त यस्येन्द्रियं विमथितुं कुहकैर्न सेकुः एतदीशानमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्थैर्यथा बुद्धिस्तदाश्रया भवद्विधा भागवताः तीर्थभूताः स्वयं विभो तीर्थीकुर्वन्ति तीर्थानि स्वान्तस्थेन गदाभृता एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रामत् अविज्ञातः कालः परमदुस्तरः अहस्तानि सहस्तानाम् अपादानि चतुष्पदां फल्गूनि तत्र महतां जीवो जीवस्य जीवनम् यस्य क्षणवियोगेन लोको ह्यप्रियदर्शनः उक्थेन रहितो ह्येषा मृतकः प्रोच्यते यथा अथवास्य पदाम्भोजा मकरन्दलिहांसतां किमन्यैरसदालापैरायुषो यदसद्ययः सारथ्यपारिषदसेवनसख्यदौत्य वीरासनानुगमनस्तवनप्रणामान् स्निग्धेषु पाण्डुषु जगत्प्रणतिं च विष्णोर्भक्तिं करोति नृपतिश्चरणारविन्दे कावासहेतविरहं पुरुषोत्तमस्य प्रेमावलोकरुचिरस्मितवल्गुजल्पैः स्थैर्यं समानमहरन् मधुमानिनीनां रोमोत्सवो मम यदङ्घ्रिविटङ्कितायाः नौत्तमश्लोकवार्तानां जुषतां तत्कथामृतं स्यात् सम्भ्रमोऽन्तकालेऽपि स्मरतां तत्पदाम्बुजम् तुलयामलवेनापि न स्वर्गं न पुनर्भवं
भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः तन्नो भवान् वै भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोतु विद्वन् तिरस्कृता विप्रलब्धाः शप्ताः क्षिप्ताः ता अपि नास्य तत्प्रतिकुर्वन्ति तद्भक्ताः प्रभवोऽपि पुनश्च भूयाद् भगवत्यनन्ते रतिः प्रसङ्गश्च तदाश्रयेषु महत्सु यां यामुपयामि सृष्टिं मैत्र्यस्तु सर्वत्र नमोद्विजेभ्यः वरीयानेष ते प्रश्नः कृतो लोकहितं नृप आत्मवित्सम्मतः पुंसां श्रोतव्यादिषु यः परः निद्रया ह्रियते नक्तं यवायेन च वावयः दिवाचार्थे हया राजन् कुटुम्बभरणेन वा तस्माद्भारत सर्वात्मा भगवान् ईश्वरो हरिः श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यश्चेच्छता भयम् एतावन् साङ्ख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसाम् अन्ते नारायणस्मृतिः एतन्निर्विद्यमानानाम् इच्छताम् अकुतो भयम् योगिनां नृपनिर्णीतं हरेर्नामानुकीर्तनम् न ह्यतोऽन्यः शिवः पन्था विशतः संसृता विह वासुदेवे भगवती भक्तियोगो यतो भवेत् तस्मात् सर्वात्मना राजन् हरिः सर्वत्र सर्वदा श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यो भगवान् नृणाम् पिबन्ति ये भगवत आत्मनः सतां कथामृतं श्रवणपुटेषु संहृतम् पुनन्ति ते विषयमिदूषिताशयम् व्रजन्ति तच्चरणसरोरुहान्तिकम् अकामः सर्वकामो वा मोक्षकाम उदारधीः तीव्रेण भक्तियोगेन यजेत पुरुषं परम् आयुर्हरति वै पुंसाम् उद्यन्नस्तं च यन्नसौ तस्यार्थे यत्क्षणो नीता उत्तमश्लोकवार्तया श्वविड्वराहोष्ट्रखरैः संस्तुतः पुरुषः पशुः न यत्कर्णपथोपेतो जातु नाम गदाग्रजः बिलेबतोरुक्रमविक्रमान्ये न शृण्वतः कर्णपुटे नरस्य जिह्वा सती दार्दुरिके वसूता न चोपगायत्युरुगाय गाथाः तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विना यदर्पणं तस्मै सुभद्रश्रवसे नमो नमः किरातहूनान्ध्रपुलिन्दपुल्कषा आभीरशुम्भा यवनाः खसादयः येन्ये च पापा यदपाश्रयाश्रयाः शुध्यन्ति तस्मै प्रभविष्णवे नमः न भारतीमेऽङ्गमृषोपलक्ष्यते न वै क्वचिन्मे मनसो मृषा गतिः न मे हृषीकाणि पतन्त्यसत्पथे यन्मे हृदौत्कण्ठ्यवता धृतो हरिः येषां स एष भगवान् दययेदनन्तः सर्वात्मनाश्रितपदो यदि निर्व्यलीकं ते दुस्तरामतितरन्ति च देवमायां नैषां ममाहमिति धीः स्वशृगालभक्ष्ये ते वै विदन्त्यतितरन्ति च देवमायां स्त्रीशूद्रहूनशबरा अपि पापजीवाः यद्यद्भुतक्रमपरायणशीलशिक्षाः तिर्यग्जना अपि किमुश्रुतधारणाये शृण्वतः श्रद्धया नित्यं गृणतश्च स्वचेष्टितं कालेन नातिदीर्घेण भगवान् विशते हृदि प्रविष्टः कर्णरन्ध्रेण स्वानां भावसरोरुहं धुनोति शमलं कृष्णः सलिलस्य यथा शरत् ज्ञानं परमगुह्यं मे यद्विज्ञानसमन्वितं सरहस्यं तदङ्गं च गृहाणगदितं मया
अहमेवासमेवाग्रे नान्यद्यत् सदसत्परं पश्चादहं यदेतच्च योऽवशिष्येत सोऽस्म्यहम् ऋतेऽर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथा तमः यथा महान्ति भूतानि भूतेषु चावशेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा अत्र सर्गो विसर्गश्च स्थानं पोषणमूतयः मन्वन्तरेशानुकथा निरोधो मुक्तिराश्रयः न ह्यल्पार्थोदयस्तस्य विदुरस्यामलात्मनः तस्मिन् वरीयसि प्रश्नः साधुवादोपबृंहितः देवस्य मायया स्पृष्टा ये चान्यत् असदाश्रिताः भ्राम्यते धीर्न तद्वाक्यैरात्मन्युक्तात्मनो हरौ तथैव चान्ये नरलोकवीरा य आहवे कृष्णमुखारविन्दं नेत्रैः पिबन्तो नयनाभिरामं पार्थास्त्रपूतः पदमापुरस्य अहोबकीयं स्तनकालकूटं जिघांसया पाययदप्यसाध्वी लेभे गतिं धातृचितं ततोऽन्यं कं वा दयालुं शरणं व्रजेम कर्मण्यनीहस्य भवो भवस्य ते दुर्गाश्रयोऽथारिभयात्पलायनं कालात्मनो यत्प्रमदायुताश्रमः स्वात्मन्रतेः खिद्यति धीर्विदामिह सुखाय कर्माणि करोति लोको न तैः सुखं वान्यदुपारमं वा विन्देत भूयस्तत एव दुःखं यदत्र युक्तं भगवान् वदेन्नः जनस्य कृष्णाद्विमुखस्य दैवाद् अधर्मशीलस्य सुदुःखितस्य अनुग्रहायेह चरन्ति नूनं भूतानि भव्यानि जनार्दनस्य कस्तृप्नुयात्तीर्थपदोऽभिधानात् सत्रेषु वस्सूरिभिरीड्यमानात् यः कर्णनाडीं पुरुषस्य यातो भवप्रदां गेहरतिं छिनत्ति सा श्रद्दधानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः हरेः पदानुस्मृतिनिर्वृतस्य समस्तदुःखाप्ययमाशु धत्ते तदस्य कौशारवशर्मदातुर्हरेः कथामेव कथासु सारम् उद्धृत्य पुष्पेभ्य इवार्तबन्धो शिवाय नः कीर्तयतीर्थकीर्तेः मार्गन्ति यत्ते मुखपद्मनीडैः छन्दःसुपर्णैर्ऋषयो विविक्ते यस्याघमर्षोदसरिद्वरायाः पदं पदं तीर्थपदः प्रपन्नाः तथापि कीर्तयाम्यङ्गा यथामति यथाश्रुतं कीर्तिं हरे स्वां सत्कर्तुं गिरम् अन्याभिदासतीम् एकान्तलाभं वचसोऽनुपुंसां सुश्लोकमौलेर्गुणवादमाहुः श्रुतेश्च विद्वद्भिरुपाकृतायां कथासुधायाम् उपसंप्रयोगम् अशेषसङ्क्लेशशमं विधत्ते गुणानुवादश्रवणं मुरारेः किं वा पुनस्तच्चरणारविन्दपरागसेवारतिरात्मलब्धा यत्सेवया भगवतः कूटस्थस्य मधुद्विषः रतिरासो भवेत्तीव्रः पादयोर्व्यसनार्दनः दुरापाह्यल्पतपसः सेवा वैकुण्ठवर्त्मसु यत्रोपगीयते नित्यं देवदेवो जनार्दनः सोऽहं नृणां क्षुल्लसुखाय दुःखं महद्गतानां विरमाय तस्य प्रवर्तये भागवतं पुराणं यदाह साक्षात् भगवान् ऋषिभ्यः मुखेन लोकार्तिहरस्मितेन परिस्फुरत्कुण्डलमण्डितेन शोणायितेन धरबिम्बभासा
प्रत्यर्हयन्तं सुनसेन सुभ्रुवा ये तु त्वदीयचरणाम्बुजकोशगन्धं जिघ्रन्ति कर्णविवरैः श्रुतिवातनीतं भक्त्या गृहीतचरणः परया च तेषां नापैषि नाथ हृदयाम्बुरुहात्स्वपुंसाम् त्वं भक्तियोगपरिभावितहृत्सरोज आस्ये श्रुतेक्षितपथो ननु नाथ पुंसां यद्यद्धियात उरुगाय विभावयन्ति तत्तद्वपुः प्रणयसे सदनुग्रहाय सोऽसावदभ्रकरुणो भगवान् विवृद्ध प्रेमस्मितेन नयनाम्बुरुहं विजृम्भन् उत्थाय विश्वविजयाय च नो विषादं माध्व्यागिरापनयतात् पुरुषः पुराणः ससर्जाङ्ग्रेन्धतामिश्रम् अथतामिश्रमादिकृत् महामोहं च मोहं च तमश्चाज्ञानवृत्तयः श्रुतस्य पुंसां शुचिरश्रमस्य नन्वञ्जसा सूरिभिरीडितोऽर्थः तत्तद्गुणानुश्रवणं मुकुन्द पादारविन्दं हृदयेषु येषां न तुष्टो भगवान् यज्ञलिङ्गो जनार्दनः तेषां श्रमो ह्यपार्थाय यदात्मा नादृतस्वयं पारावतान्यभृतसारसचक्रवाकं दात्यूहहंससुकतित्तिरिवर्हिणां यः कोलाहलो विरमते चिरमात्रमुच्चैर्भृङ्गाधिपे हरिकथाम् इव गायमाने मन्दारकुन्दकुरबोत्पलचम्पकार्ण पुन्नागनागबकुलाम्बुजपारिजाताः गन्धेर्चिते तुलसिकाभरणेन तस्य यस्मिंस्तपः सुमनसो बहुमानयन्ति यत्सङ्कुलं हरिपदानतिमात्रदृष्टैर्वैदूर्यमारकतहेममयैर्विमानैः येषां बृहत्कटितटाः स्मितशोऽभिमुख्यः कृष्णात्मनं नरज आदधुरुत्स्मयाद्यैः यन्नव्रजन्तघभिदो रचनानुवादात् शृण्वन्ति यन्यविषयाः कुकथामतिघ्नीः यास्तु श्रुताः तभगैर्भिरात्तसाराः तांस्तां क्षिपन्त्यशरणेषु तमः सुहन्ताम् तस्यारविन्दनयनस्य पदारविन्द किञ्जल्कमिश्रतुलसी मकरन्दवायुः अन्तर्गतः स्वविवरेण चकार तेषां संक्षोभमक्षरजुषामपि चित्ततन्वोः लोकांश्च लोकानुगतान् पशूंश्च हित्वाश्रितास्ते चरणातपत्रं परस्परं त्वद्गुणवादसीधु पीयूषनिर्यापितदेहधर्माः विश्रम्भेणात्मशौचेन गौरवेण दमेन च शुश्रूषया सौहृदेन वाचा मधुरया च भोः विसृज्य कामं दम्भं च द्वेषं लोभम् अघं मदम् अप्रमत्तोद्यता नित्यं तेजीयां समतोषयत् किं दुरापादनं तेषां पुंसाम् उद्दामचेतसां यैराश्रितः तीर्थपदः चरणो व्यसनात्ययः संगो यः संसृतेर्हेतुरसत्सु विहितो धिया स एव साधुषु कृतो निस्सङ्गत्वाय कल्पते नेह यत्कर्मधर्माय न विरागाय कल्पते न तीर्थपदसेवायै जीवन्नपि मृतो हि सः न युज्यमानया भक्त्या भगवत्यखिलात्मनि सदृशोऽस्ति शिवः पन्था योगिनां ब्रह्मसिद्धये प्रसङ्गमजरं पाशम् आत्मनः कवयो विदुः स एव साधुषु कृतो मोक्षद्वारमपावृतम् तितिक्षवः कारुणिकाः सुहृदः सर्वदेहिनाम् अजातशत्रवः शान्ताः साधवः साधुभूषणाः सतां प्रसङ्गान् मम वीर्यसंविदो भवन्ति हृत्कर्णरसायनः कथाः तज्जोषनादास्वपवर्गवर्त्मनि श्रद्धारतिर्भक्तिरनुक्रमिष्यति
सञ्चिन्तयेद्भगवतश्चरणारविन्दं वज्राङ्कुशध्वजसरोरुहलाञ्छनाढ्यम् उत्तुङ्गरक्तविलसन्नखचक्रबाल ज्योत्स्नाभिराहतमहृदयान्धकारम् हासंहरेरवनताखिललोकतीव्र शोकाश्रुसागरविशोषणमत्युदारम् सम्मोहनाय रचितं निजमाययास्य भ्रूमण्डलं निकृते मकरध्वजस्य मद्गुणश्रुतिमात्रेण मयि सर्वगुहाशये मनोगतिरविच्छिन्ना यथा गङ्गाम्भसोऽम्बुधौ लक्षणं भक्तियोगस्य निर्गुणस्य ह्युदाहृतम् अहैतुकी अव्यवहिता या भक्तिः पुरुषोत्तमे सालोक्यसारिष्टिसामीप्या सारूप्यैकत्वमप्युता दीयमानं न गृह्णन्ति विना मत्सेवनं जनाः कर्मणा दैवनेत्रेण जन्तुर्देहोपपत्तये त्रियाः प्रविष्ट उदरं पुंसोरेतः कणाश्रयः यन्नामधेयश्रवणानुकीर्तनात् यत्प्रह्वणाद्यत्स्मरणादपि क्वचित् स्वादोऽपि सद्यः सवनाय कल्पते कुतः पुनस्ते भगवन्नुदर्शनात् अहो बत स्वपचोतो गरीयान् यज्जिह्वाग्रे वर्तते नाम तुभ्यं ते पुस्तपस्ते जहुः सस्नुरार्य ब्रह्माणुचुर्नाम गृह्णन्ति ये ते गृहेषु कोटधर्मेषु सक्तो ग्राम्यसुखेच्छया कर्मतन्त्रं वितनुते वेदवादविपन्नधीः विद्यातपो वित्तवपुर्वयः कुलैः सतां गुणैः षड्भिरसत्तमेतरैः स्मृतौ हतायां भृतमानदुदृशः स्तब्धा न पश्यन्ति हि धाम भूयसां सत्त्वं विशुद्धं वसुदेवशब्दितं यदीयते तत्र पुमानपावृतः सत्त्वे च तस्मिन् भगवान् वासुदेवो यथोक्षजे मे नमसा विधीयते कर्णौ पिधाय निरयाजदकल्प ईशे धर्मावितर्य शृणुभिर्नृभिरस्य माने छिन्द्यात्प्रसह्य ऋषितामसतीं प्रभुश्चेत् जिह्वामसूनपि ततो विसृजेत् स धर्मः अप्यर्वाग्वृत्तयो यस्य महित्वा त्वाम्भुवादयः यथामति गृह्णन्ति स्म कृतानुग्रहविग्रहम् तमेव वत्साश्रयभृत्यवत्सलं मुमुक्षुभिर्मृग्यपदाब्जपद्धतिम् अनन्यभावे निजधर्मभाविते मनस्यवस्थाप्य भजस्व पूरुषम् यस्य यद्दैवविहितं स तेन सुखदुःखयोः आत्मानं तोषयन् देही तमसः पारमृच्छति गुणाधिकान्मुदं लिप्स्येत् अनुक्रोशं गुणाधमात् मैत्रीं समानादन्विच्छेन्नतापैरभिभूयते तरुणं रमणीयाङ्गम् अरुणोष्ठीक्षणाधरं प्रणताश्रयणं नृम्णं शरण्यं करुणार्णवम् योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् या निर्वृतिस्तनुभृतां तव पादपद्म ध्यानाद्भवज्जनकथाश्रवणेन वा स्यात् सा ब्रह्मणि स्वमहिमन्यपि नाथमाभूत् किं त्वन्तकाशिलुलितात् पततां विमानात् भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्तमहताम् अमलाशयानां येनाञ्जसोल्बणमुरोव्यसनं भवाब्धिं नेष्ये भवद्गुणकथामृतपानमत्तः तितिक्षया करुणया मैत्र्या चाखिलजन्तुषु समत्वेन च सर्वात्मा भगवान् सम्प्रसीदति शान्ताः समदृशः शुद्धाः सर्वभूतानुरञ्जनाः यान्त्यञ्जसाच्युतपदम् अच्युतप्रियबान्धवाः वरान् विभो त्वद्वरदेश्वराद्बुध
कथं वृणीते गुणविक्रियात्मनां येनारकाणामपि सन्ति देहिनां तानीश कैवल्यपते वृणेन च न कामयेनाथ तदप्यहं क्वचिन् न यत्र युष्मच्चरणाम्बुजासवः महत्तमान्तर्हृदयान्मुखच्युतो विधत्स्वकर्णायुतमेष मे वरः स उत्तमश्लोकमहन्मुखच्युतो भवत्पदाम्भोजसुधाकणानिलः स्मृतिं पुनर्विस्मृततत्त्ववर्त्मनां कुयोगिनां नो वितरत्यलम्बरैः चारुचित्रपदं श्लक्ष्णं मृष्टं गूढम् अविक्लवं सर्वेषामुपकारार्थं तदा अनुवदन्निव यत्पादसेवाभिरुचिस्तपस्विनाम् अशेषजन्मोपचितं मलं धियः सद्यः क्षिणोत्यन्वहमेधति सती यथा पदाङ्गुष्ठविनिश्रुता सरित् विनिर्धुताशेषमनोमलः पुमान् असङ्गविज्ञानविशेषवीर्यवान् यदङ्घ्रिमूले कृतकेतनः पुनर्न संसृतिं क्लेशवहां प्रपद्यते अर्थेन्द्रियारामसगोष्ठ्यतृष्णया तत्सम्मतानाम् अपरिग्रहेण च विविक्तरुच्या परितोष आत्मनि विना हरेर्गुणपीयूषपानात् अहिंसया पारमहंस्यचर्यया स्मृत्या मुकुन्दाचरिताग्र्यसीधुना यमैरकामैर्नियमैश्चाप्यनिन्दया निरीहया द्वन्द्वतितिक्षया च यत्पादपङ्कजपलाशविलासभक्त्या कर्माशयं ग्रथितमुद्ग्रथयन्ति सन्तः तद्वन्नरिक्तमतयो यतयोऽपि रुद्धा श्रोतो गणस्तमरणं भज वासुदेवम् कृच्छ्रोमहन् इह भवार्णवमप्लवेशां षड्वर्गनक्रमसुखेन तितीरिषन्ति तत्त्वं हरेर्भगवतो भजनीयमङ्घ्रिं कृत्वोडुपम्यसनमुत्तरदुस्तरार्णम् यैरीदृशी भगवतो गतिरात्मवाद एकान्ततो निगमभिः प्रतिपादिता नः तुष्यन्त्वदभ्रकरुणाः स्वकृतेन नित्यं को नाम तत्प्रतिकरोति विनोदपात्रम् यः परं ब्रह्मसः साक्षात् त्रिगुणाज्जीवसंज्ञितात् भगवन्तं वासुदेवं प्रपन्नः स प्रियो हि मे दर्शनं नोदिदृक्षूणां देहि भागवतार्चितं रूपं प्रियतमं स्वानां सर्वेन्द्रियगुणाञ्जनम् स्निग्धप्रावृद्धनश्यामं सर्वसौन्दर्यसङ्ग्रहं चार्वायतचतुर्बाहू सुजातरुचिराननं पद्मकोशपलाशाक्षं सुन्दरभ्रूसुनासिकं सुद्विजं सुकपोलास्यं समकर्णविभूषणम् अथानगाङ्घ्रेस्तव कीर्तितीर्थयोरन्तर्बहिस्नानविधूतपाप्मनां भूतेष्वनुक्रोशसुसत्त्वशीलनां स्यात्सङ्गमोऽनुग्रह एष नस्तव न यस्य चित्तं बहिरर्थविभ्रमं तमो गुहायां च विशुद्धमाविशत् यद्भक्तियोगानुगृहीतमञ्जसा मुनिर्विचष्टे ननु तत्र ते गतिम् गृहेषु कोटधर्मेषु पुत्रदारधनार्तधीः न परं विन्दते मूढो भ्राम्यन् संसारवर्त्मसु क्षुत्परीतो यथा दीनः सारमेयो गृहं गृहं चरन् विन्दन्ति यद्दिष्टं दण्डम् ओदनमेव वा तथा कामाशयो जीवा उच्चावचपथा भ्रमन् उपर्यधो वा मध्ये वा याति दुष्टं प्रियाप्रियम् मन एव मनुष्यस्य पूर्वरूपाणि शंसति भविष्यतश्च भद्रं ते तथैव न भविष्यतः नमो विशुद्धसत्त्वाय हरये हरिमेधसे वासुदेवाय कृष्णाय प्रभवे सर्वसात्वताम् यावत्ते मायया स्पृष्टा भ्रमाम इह कर्मभिः तावद्भवत्प्रसङ्गानां सङ्गस्यान्नो भवे भवे
तेषां विचरितां पद्भ्यां तीर्थानां पावनेच्छया भीतस्य किं न रोचेत तावकानां समागमः श्रुतेन तपसा वा किं वचोभिश्चित्तवृत्तिभिः बुद्ध्या वा किं निपुणया बलेनेन्द्रियराधसा किं वा योगेन साङ्ख्येन न्यासस्वाध्याययोरपि किं वा श्रेयोभिरन्यैश्च न यत्रात्मप्रदो हरिः यथा तरोर्मूलनिषेचनेन तृप्यन्ति तत्स्कन्धभुजोपशाखाः प्राणोपहाराच्च यथेन्द्रियाणां तथैव सर्वार्हणमच्युतेज्य दयया सर्वभूतेषु सन्तुष्ट्या येन केन वा सर्वेन्द्रियोपशान्त्या च तुष्यत्याशु जनार्दनः न तस्य कश्चित् तपसा विद्यया वा न योगवीर्येण मनीषया वा नैवार्थधर्मैः परतः स्वतो वा कृतं विहन्तुं तनुभृद्विभूयात् नैवं विधः पुरुषकार उरुक्रमस्य पुंसां तदङ्घ्रिरजसा जितषड्गुणानां चित्रं विदूरविगतः सकृदाददीत यन्नामधेयमधुना स जहाति बन्धम् नायं देहो देहभाजां नृलोके कष्टान् कामानर्हते विड्भुजां ये तपो दिव्यं पुत्रकायेन सत्वं शुद्धेद्यस्माद्ब्रह्मसौख्यं त्वनन्तम् महत्सेवां द्वारमाहुर्विमुक्तेः तमोद्वारं योषितां सङ्गिसङ्गं महान्तस्ते समचित्ताः प्रशान्ता विमन्यवः सुहृदः साधवो ये नूनं प्रमत्तः कुरुते विकर्म यदिन्द्रियप्रीतय आपृणोति न साधु मन्ये यत आत्मनोऽयम् असन्नपि क्लेशद आसदेहः पराभवस्तावदबोधजातो यावन्न जिज्ञासत आत्मतत्त्वं यावत्क्रियास्तावदिदं मनो वै कर्मात्मकं येन शरीरबन्धः पुंसस्त्रिया मिथुनी भावमेतं तयोर्मिथो हृदयग्रन्थिमाहुः अहो गृहक्षेत्रसुताप्तवित्तैर्जनस्य मोहोऽयमहं ममीति गुरुर्न स स्यात् स्वजनो न स स्यात् पिता न स स्यात् जननी न स स्यात् दैवं न तत्स्यान्न पतिश्च स स्यान् न मोचयेद्यः समुपेतमृत्युम् नित्यं ददाति कामस्य छिद्रं तम् अनुयेरयः योगिनः कृतमैत्रस्य पत्युर्जायेव पुंश्चलीम् कामो मन्युर्मदो लोभः शोकमोहभयादयः कर्मबन्धश्च यन्मूलः स्वीकुर्यान् को नु तद्बुधः राजन्पतिर्गुरुरलं भवतां यदूनां दैवं प्रियः कुलपतिः क्वच किङ्करो वः अस्त्वेवमङ्गभगवान् भजतां मुकुन्दो मुक्तिं ददाति कर्हिचित् स्म न भक्तियोगम् नाहं विशङ्के सुरराजवज्रान् न त्र्यक्षशूलान् न यमस्य दण्डात् नाग्न्यार्क्यसोमानिलवित्तपास्त्रात् शङ्खे भृशं ब्रह्मकुलावमानात् रघुगणैतत्तपसा न याति न चेज्यया निर्वपणाद्गृहाद्वा न छन्दसा नैव जलाग्निसूर्यैर्विना महत्पादरजोऽभिषेकम् न ह्यद्भुतं त्वच्चरणाब्जरेणुभिर्हतां हसो भक्तिरधोक्षजेमला मौहूर्तिकाद्यस्य समागमाच्च मे दुस्तर्कमूलोपहतो विवेकः वदन्ति विश्वं कवयः स्म नश्वरं पश्यन्ति चाध्यात्मविदो विपश्चितः तथापि मुह्यन्ति तवाजमायया सुविस्मितं कृत्यमजं नतोऽस्मितम् यस्यास्ति भक्तिर्भगवत्यकिञ्चन सर्वैर्गुणैस्तत्र समासते सुराः हरावभक्तस्य कुतो महद्गुण मनोरथेन सति धावतो बहिः यत्तद्विशुद्धानुभवमात्रमेकं स्वतेजसाध्वस्तगुणव्यवस्थं प्रत्यक्प्रशान्तं सुधियोपलम्भनं
ह्यनामरूपं निरहं प्रपद्ये न जन्म नूनं महतो न सौभगं न वान्न बुद्धिर्न कृतिस्तोषहेतुः तैर्यद्विसृष्टानपि नो वनौकसः चकार सख्ये बत लक्ष्मणाग्रजः कर्तास्य सर्गादिषु यो न बध्यते न हन्यते देहगतोऽपि दैहिकैः द्रष्टुर्न दृग्यस्य गुणैर्विदूष्यते तस्मै नमोऽसक्तविविक्तसाक्षिणे न यत्र वैकुण्ठकथा सुधापगा न साधवो भागवतास्तदाश्रयाः न यत्र यज्ञेशमखा महोत्सवाः सुरेशलोकोऽपि न वै स सेव्यताम् सत्यं दिशत्यर्थितमर्थितो नृणां नैवार्थतो यत्पुनरर्थितायतः स्वयं विधत्ते भजतामनिच्छताम् इच्छापिधानं निजपादपल्लवम् क्वचिन्निवर्तते भद्रात् क्वचिच्चरति तत्पुनः प्रायश्चित्तमथोपार्थं मन्ये कुञ्जरशौचवत् केचित् केवलया भक्त्या वासुदेवपरायणाः अघं धुन्वन्ति कार्त्स्न्येन नीहारमिव भास्करः सकृन्मनः कृष्णपदारविन्दयोर्निवेशितं तद्गुणरागियैरिह न ते यमं पाशभृतश्च तद्भटान् स्वप्नेऽपि पश्यन्ति हि जीर्णनिष्कृताः साङ्केत्यं पारिहास्यं वा स्तोभं हेलनमेव वा वैकुण्ठनामगृहणम् अशेषाघहरं विदुः तैस्तान्यघानि पूयन्ते तपोदानव्रतादिभिः नाधर्मजं तद्धृदयं तदपीशाङ्घ्रिसेवया अज्ञानादथवाज्ञानात् उत्तमश्लोकनामयत् सङ्कीर्तितम् अघं पुंसो दहेत् एधो यथा नलः म्रियमाणो हरेर्नाम गृणन् पुत्रोपचारितम् अजामिलोऽप्यगाद्धामा किमुत श्रद्धया गृणन् धर्मं तु साक्षात् भगवत्प्रणीतं न वै विदुर्षयो नापि देवाः न सिद्धमुख्या असुरा मनुष्याः कुतोऽनु विद्याधरचारणादयः एतावनेव लोकेऽस्मिन् पुंसां धर्मः परस्पृतः भक्तियोगो भगवती तन्नामग्रहणादिभिः ते देवसिद्धपरिगीतपवित्रगाथा ये साधवः समदृशो भगवत्प्रपन्नाः तान्नोपसीदत हरेर्गदयाभिगुप्तान् नैषां वयं न च वयः प्रभवाम दण्डे जिह्वा न वक्ति भगवद्गुणनामधेयं चेतश्च न स्मरति तच्चरणारविन्दम् कृष्णाय नो नमति यच्चिर एकदापि तानानवध्वमसतो कृतविष्णुकृत्यान् अहो दैन्यमहो कष्टं पारत्यैः क्षणभङ्गुरैः यन्नोपकुर्यादस्वार्थैर्मर्त्यः स्वज्ञातिविग्रहैः अहं हरे तव पादैकमूल दासानुदासो भवितास्मि भूयः मनः स्मरेतासु पतेर्गुणांस्ते गृणीतवाक्कर्म करोतु कायः न नाकपृष्ठं न च पारमेष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धेरपुनर्भवं वा समञ्जसत्वा विरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यथा वत्सतराः क्षुधार्ताः प्रियं प्रियेव व्युषितं विषण्णा मनोरविन्दाक्षदिदृक्षते त्वाम् ममोत्तमश्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः तन्माययात्मात्मजदारगेहेष्वासक्तचित्तस्य न नाथ भूयात् मुक्तानामपि सिद्धानां नारायणपरायणः सुदुर्लभः प्रशान्तात्मा कोटिष्वपि महामुने संसारचक्र एतस्मिन् जन्तुरज्ञानमोहितः भ्राम्यन् सुखं च दुःखं च भुङ्क्ते सर्वत्र सर्वदा गुणप्रवाह एतस्मिन् कश्यापः कोऽन्वनुग्रहः
कः स्वर्गो नरकः को वा किं सुखं दुःखमेव वा नारायणपराः सर्वे न कुतश्चन बिभ्यति स्वर्गापवर्गनरकेषु अपि तुल्यार्थदर्शिनः हरे कृष्ण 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 हरे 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 राम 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 हरे हरे